নমস্তুতে। শ্বেতাম্বর ধরে দেবী নানালঙ্কার ভূষিতে জগৎস্থিতে জগন্মাত মহালক্ষ্মী নমস্তুতে। জগৎস্থিতে জগন্মাত মহালক্ষ্মী নমস্তুতে। महालक्ष्मीष्टकं स्तोत्रं ज पठेत् भक्तिमन्तरः सर्वसिद्धिमहाप्नोति राज्यं प्राप्नोति सर्वदा। एककालं पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधान्यं समन्वितं त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मी भवे नित्यं प्रसन्ना वरदा शुभा। इति इन्द्रकृतं श्रीमहालक्ष्मी अष्टकं सम्पूर्णम्।